अथ वायुक्रियाधिकरणं द्वितीयेऽध्याये चतुर्थे प्राणपादे चतुर्थम् अधिकरणं वायुक्रियाधिकरणं। न वायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति। पंचवृत्तिः मनोवद्व्यपदिश्यते इति सूत्रचतुष्टयात्मकम् इदं वायुक्रियाधिकरणम्। अयं वायुः इन्द्रियाणाम् अपेक्षया सर्वेषाम् अपेक्षया श्रेष्ठः। सः श्रेष्ठः वायुः सामान्यरूपेण सामान्यम् इत्येवं रूपेण न भवति, वायुक्रिया वा न भवति, किन्तु अयं वायुः विशिष्टः वायुः, प्राणवायुः। प्राणवायुः अयं विशिष्टः कथम् इति चेत् पञ्चधा वृत्तेः तस्य विद्यमानत्वात् सः श्रेष्ठः। तत् कथमिति अस्मिन् अधिकरणे उपपादयति। तदादौ अस्य अधिकरणस्य पारायणं न वायुक्रिये पृथगुपदेशात्। किमयं श्रेष्ठप्राणः वायुमात्रम् उत तत्क्रिया, अथ वायुरेव कश्चन विशेषमापन्नः इति संशयः। वायुमात्रमिति प्रथमः पक्षः। यः प्राणः स वायुः इति व्यपदेशात्। वायुमात्रे प्राणप्रसिद्ध्यभावात् उच्छ्वासनिश्वासरूपवायुक्रियायां प्राणप्रसिद्धेः वायोः क्रियाविशेषः एव प्राणः इति द्वितीयः पक्षः। राद्धान्तस्तु न वायुमात्रं न तत्क्रिया वा प्राणः अपितु देहधारणयोग्यतादिरूपविशेषमापन्नः वायुः। एतस्माज्जायते प्राणः। मनः सर्वेन्द्रियाणि च खं वायुः इति वायुप्राणयोः पृथगुत्पत्त्युपदेशात्। क्रियायाश्च पृथगुपदेशो न संभवति। तेजः प्रभृतिषु अदर्शनात् चक्षुरादिकरणैः सह जीवोपकरणतया उपदेशात् देहेन्द्रियधारणरूप उपकार आधिक्यात् चक्षुरादिभ्यः प्राधान्यवचनाच्च न क्रियामात्रम्। सूत्रार्थस्तु न वायुक्रिये पृथगुपदेशात्। वायुमात्रं तत्क्रियावान् प्राणः पृथगुपदेशात्। प्राणो जायते खं वायुः इति पृथगुत्पत्तिरुपदिश्यते। वायोः पृथगुपदिष्टतया तस्मादन्यः अयं प्राणः किम् अग्न्यादिवत् भूतान्तरम् इत्याशङ्क्याः। चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः तु शब्दः शङ्कानिवृत्त्यर्थः। प्राणो न आकाशादिवद्भूतान्तरम् अपितु वायुरेव अवस्थान्तरमापन्नः। चक्षुरादिवज्जीवोपकरणं तच्च उपकरणत्वम् उपकरणभूतैः इन्द्रियैः सह शिष्ट्यादिभ्यः अवगम्यते। शिष्टः
शासनं शिष्टिः शासनम् उपदेशः उपदिश्यते हि अयं प्राणः चक्षुरादिभिः सह प्राणसंवादादिषु तत्सजातीयत्वे हि तत् उपपद्यते प्राणशब्दगृहीतेषु करणेषु अस्य योऽयं मुख्यप्राणः इति विशिष्याभिधानात् आदिशब्देनोक्तं तदपि तत्सजातीयत्वे हि संभवति अकरणत्वाच्च न दोषः तथा हि दर्शयति अकरणत्वात् करणं क्रिया अकरणत्वं क्रियारहितत्वम् अक्रियत्वात् जीवोपकरणभूतस्य प्राणस्य जीवोपकारकक्रियारहितत्वेपि न दोषः उत्पादयितुं शक्यः इति श्रुतिरेव तथा हि दर्शयति उपकारप्रकारं दर्शयति अक्रियत्वादस्य प्राणस्य जीवं प्रत्युपकारविशेषणरूपक्रियारहितत्वाच्च यो दोषः उद्भाव्यते स नास्ति यतः उपकारविशेषरूपां शरीरेन्द्रियधारणात्मकक्रियां दर्शयति श्रुतिरेव तथा दर्शयति उपकारप्रकारं दर्शयति श्रुतिः यस्मिन्नुत्क्रान्तः इदं शरीरं पापिष्ठतरमिव दृश्यते सवश्रेष्ठः इति वागादिमुख्यप्राणपर्यन्तानि करणानि प्रत्येकम् अभिधाय प्राणोत्क्रमणे शरीरेन्द्रियशैथिल्याभिधानात् पञ्चवृत्तिर्मनोवद्व्यपदिश्यते प्राणापानादिनाम विभागे एक एव प्राणः इत्याह प्राणापानादिवृत्तिभेदात् प्राण एव पञ्चधा व्यपदिश्यते मनोवत् यथा एकमेव मनः कामादिवृत्तिभेदेन तैः शब्दैः अभिधीयते इति श्रुतिराह कामसङ्कल्पः इत्यारभ्य ह्रीर्धीर्भीत्येतत् सर्वं मन एव इति अपानादिसमानपर्यन्तं व्यपदिश्य एतत् सर्वं प्राण एव इति व्यपदेशात् प्राण एव पञ्चवृत्तिः इत्यवगम्यते इति वायुक्रियाधिकरणम् न वायुक्रिये पृथगुपदेशात् वायुः तत्क्रिया वा न अपि तु विशिष्टः वायुः एव प्राणः इत्यनेन उच्यमानः सामान्यवायोः क्रिया वा न अपि तु कश्चन विशिष्टः वायुः एव प्राणः अत्र वायुः प्राणः श्रेष्ठः प्राणः इति चेत् वायुमात्रं न प्राणः इति चेत् वायुः न प्राणः इति चेत् यः वायुः उच्छ्वासनिश्वासे भवति सः अतः उच्छ्वासनिश्वासक्रिया भवति खलु तदेव प्रधानम् अतः प्राणः इति चेत् उच्छ्वास निश्वासक्रियावस्थमेव अतः क्रियायाः एव तत्र प्राधान्यम् उच्छ्वासनिश्वासक्रिया एव प्राणः न
वायुरेव कंचन विशेषं प्राप्तः सः प्राणः। कंचन विशेषमापन्नः वायुः प्राणः। कोऽयं विशेषः इति चेत् उच्छ्वास निश्वास क्रियायां तदाधारेण च तत्तत् स्थानेषु अवस्थानं हृदि गुदे नाभौ सर्वगतत्वेन रूपेण अवस्थानं भवति चेत् सः वायुः प्राणः। सः वायुः प्राणः एव पंचधा अवस्थितः पंचनाम्नाभिहितो भवति इति सिद्धान्तः। अतः स्पष्टयति त्रिकोटिकः संशयः किमयं श्रेष्ठप्राणः यो वर्तते सः वायुमात्रम् उत तत्क्रिया अतः वायुक्रिये इति प्रोक्तम्। वायुक्रिये न द्विवचनप्रयोगः, वायुः तत्क्रिया च तदुभयम्। अतः वायुक्रिये इति द्विवचनेन प्रयोगः। क्रिया क्रिये इति वायुक्रिये। वायुरपि श्रेष्ठः न, वायुक्रिया अपि श्रेष्ठा न अत्र प्रोक्ता प्राणशब्देन। अपि तु यत् सः वायुः यः विशेषमापन्नः भवति सः प्राणः भवति। वैशिष्ट्यं प्राप्नोति उच्छ्वास निश्वासादिना हृदयगुहायाम् अवस्थितत्वेन रूपेण, हृदि अवस्थितत्वेन रूपेण, तदानीं सः प्राणः भवति। हृदयगुहायां हृदये अवस्थितो भवति, गुहायाम् इति नापेक्षितं, हृदये अवस्थितो भवति, गुदपर्यन्तं गच्छति, गुदे अवस्थितो भवति, तत्तादृशवैशिष्ट्यं प्राप्नोति, विशेषमापन्नः भवति, तदानीम् अपानः। नाभौ संस्थितः भवति तदानीम् उदानः। स एव प्राणवायुः एव। वायुः एव विशेषमापन्नः प्राणो भवति, विशेषमापन्नः उदानो भवति, विशेषमापन्नः व्यानो भवति, विशेषमापन्नः समानः भवति। अतः स्पष्टयति प्राणः विशेषमापन्नः एव प्राणः। वायुमात्रं नास्ति, तत्क्रिया अपि न। अत्र वायुमात्रम् इति भवति चेत् प्राणप्रसिद्धिः तत्र न भवति। उच्छ्वासनिश्वासरूपेण हृदि भवति चेदेव सः प्राणः। बहिः क्षेत्रे भवति चेत् सः वायुः प्राणो न भवति। अतः विशेषमापन्नः एव प्राणः भवति। वायोः क्रियाविशेषः एव प्राणः इति द्वितीयः पक्षः। अतः वक्ति अत्र क्रियाविशेषोऽपि प्राणः न। क्रियाविशेषापेक्षयापि अयं भिन्नः। अतः योग्यता क्रिया देहधारण योग्यतादिरूप विशेषमापन्नः वायुः।
तदेव अत्र स्पष्टयति। देहं धारयति खलु अयं प्राणः, तादृशयोग्यता यस्य वर्तते सः वायुः प्राणः, सः एव वायुः हृदि गुदे स्थितः, नाभौ स्थितः, सर्वत्र स्थितः अपि देहं धारयति। परन्तु स्थानभेदेन एतेषां कृते भिन्न भिन्न नामाभिधानम्, परन्तु सर्वोऽपि एक एव। तदेव अत्र दर्शयति। तत् कथं ज्ञायते इति चेत् स्पष्टयति। एतस्माज्जायते प्राणः मनःषष्ठेन्द्रियाणि च। एतस्माज्जायते परमपुरुषाज्जायते किम्? प्राणः। मनः षष्ठम् इन्द्रियम् इति चेत् तत्पूर्वतरपञ्चेन्द्रियाणि च। तर्हि तत्र एतस्मात् जायते प्राणः, एतस्मात् परमपुरुषात् जायते प्राणः, एवं इंद्रियाणि सर्वेन्द्रियाणि मनः सर्वेन्द्रियाणि च इति एकादशेन्द्रियाणि। खञ्च पश्यन्तु, खं वायुः इति वायुप्राणयोः पृथगुत्पत्त्युपदेशात्। प्राणः इत्येवं रूपेण मनःषष्ठानि इन्द्रियाणि, प्राणः इति एवं रूपेण तत्र उत्पत्तिः एतस्मात् जायते प्राणः इत्युक्तः। अनन्तरम् अग्रिमसृष्टौ पृथिवी वायुः इत्यादीनां सृष्टिप्रकथनवेलायां पुनः तत्र वायुः इत्येवं रूपेण सृष्टौ वक्ति। अतः सृष्टः प्राणः अन्यः, सृष्टः वायुः अन्यः। अन्यत्वादेव हेतोः सः प्राणः परस्परपुरुषात् सृष्टः। एवञ्च मनःषष्ठानि, एवञ्च खं वायुः इत्येवं रूपेण खम् आकाशं, वायुः इति आकाश, वायुः इति वायोः पृथक् सृष्टिं वक्ति। यदि एतदेव तत् तर्हि पृथक् उपपादनं न भवेत्। वायुरेव प्राणः चेत् वायोरपेक्षया भिन्नत्वात् अस्य पृथक् उपदेशः, प्राणानां भिन्नत्वात्। अतः प्राणापेक्षया वायुः भिन्नः एव। अतः वायुप्राणयोः पृथगुत्पत्त्युपदेशात्। क्रियायाश्च पृथगुपदेशो न सम्भवति। तत्र वायुक्रिया इति वदामः चेत् श्रेष्ठः प्राणवायुः अथवा तत्क्रिया उच्छ्वासनिश्वासरूपक्रिया वा इति चेत् तत्क्रियायाः पृथक् उपदेशः तत्र नास्ति। क्रियायाश्च पृथगुपदेशो न सम्भवति। क्रिया तेजः प्रभृतिषु नास्ति, वायुर्वायावेव क्रिया। अतः तेजः प्रभृतिषु सा क्रिया अत्र उपपादिता नास्ति। एवञ्च यथा चक्षुरादिकं करणं भवति तथा प्राणः अपि करणं भवति। कः? मुख्यप्राणः, पञ्चदावृत्तिप्राणः, श्रेष्ठः प्राणः, न वायुमात्रम्। वायोः श्रैष्ठ्यम् अत्र न उपपादयति, प्राणानां श्रैष्ठ्यम् उपपादयति, इन्द्रियाणां श्रैष्ठ्यम् उपपादयति। कुतः? इन्द्रियाणि उपकरणानि। यथा इन्द्रियाणि उपकरणानि तथा वायुः
एषः प्राणः अपि वायुविशेषरूपेण विद्यमानः प्राणः अपि श्रेष्ठः मुख्यः। जीवस्य कृते एषः वायुः अपि उपकरणं, प्राणरूपः वायुः अपि उपकरणं। जीवस्य कृते उपकरणतया उपदेशात् देहेन्द्रियधारणरूप उपकार आधिक्यात् चक्षुरादिभ्यः प्राधान्यवचनाच्च न क्रियामात्रम्। देहः इंद्रियं एतेषां धारणे उपकारकत्वं प्राणवायोः अस्ति। सर्वथा एतस्मिन् शरीरे इन्द्रियादिकं चक्षुर्वा श्रोत्रं वा घ्राणो वा त्वग्वा जिह्वारूप नासिका वा नावस्थातुमर्हति एतस्य कृपा विशेषो न भवति चेत्। अतः स्पष्टयति उपकारे एतस्य आधिक्यं कुत्र? देहे इन्द्रियधारणे, देहे इन्द्रियधारणे देहधारणे च प्राणानां प्राणरूपवायोः उपकारकत्वम्। उपकारकत्वं केवलं न, उपकारके आधिक्यमपि। नाम चक्षुरादि इन्द्रियाण्यपि देहे उपकारकं न भवितुमर्हति यावता प्राणवायोः कृपाविशेषः न भवति। प्राणवायुः अत्र उपस्थाय अनुग्रहं करोति चेदेव इन्द्रियादिना एषः द्रष्टुं शक्नोति, श्रोत्रादिना श्रोतुं शक्नोति। अतः उपकारके एतेषां प्राणानां तु आधिक्यम्। अतः चक्षुरादिभ्यः अपि इदं प्रधानं भवति। चक्षुरादि इन्द्रियाणि कदाचित् न भवति चेदपि एषः द्रष्टुं श्रोतुं गन्तुम् आगन्तुम् अवगन्तुं प्रभवति, आघ्रातुमपि प्रभवति। चक्षुरादिभ्यः प्राधान्यवचनाच्च इदं प्राणः क्रियामात्रं न भवति। उच्छ्वासनिश्वासरूप क्रियारूपवायुः प्राणः, अतः क्रिया एव प्रधानं तत्र इति क्रियायाः प्राधान्यं तत्र नास्ति। तदस्ति सः प्राणवायुः तस्य क्रियां तत् करोति, तस्य क्रिया एव उच्छ्वासनिश्वासादिकं तत् कुत्र भवति इति चेत् हृदि भवति। अतः न वायुक्रिये पृथगुपदेशात् वायुमात्रं तत्क्रिया वा न प्राणः पृथगुपदेशात् पृथक्त्वेन रूपेण उपदेशात्। वायोः पृथगुपदिष्टतया तस्मादन्यः अयं प्राणः किम् अग्न्यादिवत् भूतान्तरं। वायोः अपेक्षया एषः प्राणः भिन्नरूपेण उक्तः। यतोहि अग्रे पृथिवी यत् खं वायुः इति उपपादयति। खं नाम आकाशं, वायुः इति वायुः, सामान्यवायुः। एवं सामान्यवायुः पृथग्रूपेण प्रोक्तः, प्राणः इत्येवं रूपेण अत्र पृथग्रूपेण प्रोक्तः। अतः पञ्चभूतानां मध्ये एव प्राणः इत्याकारकः अपरः भूतविशेषः इति षड्भूतानि इत्येवं रूपेण भवति वा इति कदाचित् पुनः सन्देहः भवेत्। पृथग् उपदेशात् अस्यापि पृथक्त्वं प्राणानां, यद्यपि प्राणः अत्यन्तं प्रधानः
अतः एतत् सम्भवति वा इति कदाचित् सन्देहः स्यात्। तदर्थं वक्ति चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः। प्राणः भूतान्तरं नास्ति। प्राणः भूतानां मध्ये एव वायुरूपमेव भूतां तत्। परन्तु प्राणः श्रेष्ठः भवति, प्रधानः भवति। तदाधारेणैव अन्यानि इन्द्रियाणि अत्र अवतिष्ठन्ते। अतः तत् शैष्ठ्यप्रतिपादनार्थमेव अत्र प्राणः इत्येवं रूपेण पृथग् रूपेण प्रोक्तम्। अतः इदं भूतान्तरम् इति तु न सन्दिग्धव्यं, सन्देग्धव्यम्। अतः प्राणः आकाशादिवत् न भूतान्तरम् अपि तु वायुरेव अवस्थान्तरमापन्नः। वायुरेव एषः प्राणः, परन्तु अन्याम् अवस्थां प्राप्नोति तदानीं प्राणः इति उच्यमानः भवति। प्राणवायुः एव अन्यस्याम् अवस्थायां स्थितो भवति चेत् तदानीम् अपानः, व्यानः इत्यादि भिन्नभिन्नरूपेण अभिहितो भवति। अपि तु वायुरेव अवस्थान्तरमापन्नः चक्षुरादिवत् जीवोपकरणम्। चक्षुरादिवत् जीवस्य कृते एषः प्राणः उपकरणरूपेण भवति। सहयोगिरूपेण भवति चेत् सहकारिकारणम् अन्यत् किमपि इति वदामः, परन्तु उपकारकरूपेण भवति, करणरूपेण भवति। यथा चक्षुरादि इन्द्रियाणां करणत्वरूपेण प्राधान्यम् एतेषां चक्षुरादि उपकरणानाम् अपि अवस्थाने अयं प्राणवायुः प्राधान्यं स्थानम् अवाप्नोति, प्रधानं स्थानम् अवाप्नोति। अतः प्राणानाम् इन्द्रियाद्यपेक्षयापि श्रेष्ठत्वं ज्येष्ठत्वं च। इन्द्रियैः सह शिष्ट्यादिभ्यः तत्सह शिष्ट्यादिभ्यः तत्सह तेन सह शिष्ट्यादिभ्यः शासनादिभ्यः इत्यर्थः उपदेशादिभ्यः। इन्द्रियैः सह एतेषां प्राणानाम् उपदेशः अस्ति। अतः इन्द्रियाणि प्रधानरूपाणि। तत् स्पष्टयति। तत्सह शिष्ट्यादिभ्यः तत्सह तेन सह शिष्ट्यादिभ्यः। शिष्टिः शासनम् उपदेशः। उपदिश्यते अयं प्राणः प्रधानरूपेण कुत्र? प्राणसंवादादिषु। प्राणः एवञ्च इन्द्रियाणि एतेषां संवादः यत्र भवति तत्संवादे एतस्य मुख्यप्राणस्य प्राणस्य शैष्ठ्यम् अभिहितं भवति, जैष्ठ्यञ्च अवगतं भवति। शासनम् उपदेशः। उपदिश्यते इति अयं प्राणः चक्षुरादिभिः सह प्राणसंवादादिषु। चक्षुरादिभिः सहैव संवादः। प्राणः नाम इन्द्रियाणि, प्राणः नाम मुख्यप्राणः। अनयोः द्वयोः यत्र संवादः भवति, अहं श्रेष्ठः इति, तत्र मुख्यप्राणः एव प्रधानो भवति। तत्सजातीयत्वे हि तत् उपपद्यते। चक्षुरादिभिः सह प्राणसंवादादिषु सहशिष्टिः उपदेशः।
सहशिष्ट्यादिभ्यः इत्यस्ति खलु, तत् सजातीयत्वे हि तत् उपपद्यते। एवञ्च वायु सजातीयत्वात् एतस्य प्राणस्य वायुत्वमपि उपपद्यते। वायुरेव अयं प्राणः, परन्तु तस्य पृथग् अवस्थानमस्ति खलु तत्, अतः तदाधारेण एषः कः प्राणः तस्मात् अन्यः भिन्नः। तत्सजातीयत्वे हि तत् उपपद्यते। वायुसजातीयत्वे हि तस्य वायुत्वमपि उपपद्यते। वायुत्वमस्ति, परन्तु वायुरेव श्रेष्ठ अवसरे प्राणः इत्येवं रूपेण भवति। प्राणशब्दगृहीतेषु करणेषु अस्य अथ योऽयं मुख्यप्राणः इति विशिष्याभिधानात्। प्राणशब्दनिर्दिष्टेषु करणेषु उपकरणेषु इन्द्रियाणि मनः 11 एवं प्राणः नाम मुख्यप्राणः नाम सामान्यवायुः न, देशविशेष अवस्थानं प्राप्तः वायुः प्राणः इति। यः अयं प्राणः इति एतेषां मध्ये विद्यमानमेव प्राणम् उपादाय तं मुख्यत्वेन रूपेण मुख्यप्राणः इत्येवं रूपेण उपपादयति। अतः मुख्यः तस्य मुख्यः चेत् प्रधानः, तस्य प्राधान्यं कथम् इति चेत् एतदधीनं शरीरम्, एवञ्च शरीरमेव न, शरीरे यत् उपकरणरूपेण चक्षुरादीनि वर्तन्ते तानि इन्द्रियाण्यपि एतत् मुख्यप्राण अधीनमेव भवति, एतस्य मुख्यप्राणस्य अधीनमेव भवति। अतः मुख्यप्राणः इत्याकारकः तेभ्यः सर्वेभ्यः अपि प्रधानः भवति, मुख्यः भवति, प्रमुखः भवति इति विशिष्य अभिधानात् अयं मुख्यप्राणः इत्याकारकः प्रधानः भवति। सः चक्षुरादिवत् श्रेष्ठः भवति। तदपि तत्सजातीयत्वे हि सम्भवति। तदपि प्राणस्य मुख्यत्वं वायुसजातीयत्वेनैव सम्भवति। वायुसजातीयत्वमेव नास्ति चेत् सः वायुः प्राणः प्रधानः कथं भवति, प्रमुखः कथं भवति इत्यर्थः। अतः चक्षुरादिवत् एषः मुख्यप्राणः प्रधानः, तत्सहैव उपपादनात् तत्सहशिष्टिः, सहैव उपदेशः, सहशिष्टिः शासनं, तेन सह उपदेशः, प्राणस्य इन्द्रियादिभिः सहैव उपदेशो भवति। सहैव उपदेशात् सहशिष्टिः इत्येवं रूपेण विद्यमानत्वात् प्राणसंवादप्रसङ्गे स च वायुः मुख्यः भवति इत्यर्थः। अकरणत्वाच्च न दोषः तथा हि दर्शयति। करणम् अकरणम्, अकरणत्वात् करणम्, अकरणत्वात् करणम् इति चेत् तत् क्रिया।
करणं एतत् एवं रूपेण न भवति। यथा इन्द्रियादीनि करणानि तथा मुख्यप्राणः करणमिति न भवति। परन्तु तद् अस्ति चेदेव इन्द्रियाण्यपि अत्र भवन्ति। वायुः नास्ति, मुख्यप्राणः नास्ति, तर्हि इन्द्रियादिकमपि एतत् शरीरे भवितुं स्थातुं नार्हन्ति। अतः क्रियारहितत्वात् क्रिया, अक्रियत्वात् जीवोपकरणभूतस्य प्राणस्य जीवोपकारकक्रियारहितत्वेपि न दोषः उत्पादयितुं शक्यः इति श्रुतिरेव तथा हि दर्शयति, उपकारप्रकारं दर्शयति। कुत्र? यस्मिन् उत्क्रान्तः इदं शरीरं पापिष्ठतरमिव दृश्यते सवश्रेष्ठः। इदं शरीरं यस्य उत्क्रमणं भवति चेत्, क्रिया भवति चेत् पापिष्ठतरमिव इव दृश्यते। सर्वथा कस्यापि कार्यस्य कृते इदम् उपयुक्तमेव न भवति, तथा एतत् हीनं भवति। सः वः श्रेष्ठः। तदानीम् एकैकोऽपि अहं बहिर्निर्गच्छामि चेत् एतत् पापिष्ठतरं भवति वा इति पश्यति, पापिष्ठतरं न भवति। यद्यपि एकैक इन्द्रियहीनं भवति, तेन तस्य सर्वथा शरीरस्य तुच्छता न भवति। यदा च प्राणः एतस्मात् शरीरात् उत्क्रान्तो भवति, तदानीम् एतत् शरीरं पापिष्ठतरं, हीनतरं, तुच्छं, सर्वथा अनुपयुक्तं भवति। केवलं शरीरमेव न, शरीरगतानि इन्द्रियाण्यपि इमानि सर्वाण्यपि चक्षुरादीनि अत्र अवस्थातुं नार्हन्ति। तान्यपि इन्द्रियाणि शक्तिहीनानि भवन्ति, निष्क्रियाणि भवन्ति, कार्यहीनानि भवन्ति, स्थातुमपि नार्हन्ति। अतः यद् अयं प्राणः मुख्यः, प्रधानः, श्रेष्ठः, श्रेष्ठतरः इत्यपि वक्तुं शक्यते, श्रेष्ठतमः इत्यपि वक्तुं शक्यते। पश्यन्तु, यथा चक्षुः, श्रोत्रं, मनः, रसनेन्द्रियं, घ्राणेन्द्रियं, एकैकमपि एकैकां क्रियाम् उपादाय तदाधारेण करणं भवति। परन्तु प्राणः हृदि स्थितः, गुदे स्थितः, अपाने स्थितः, शरीरे सर्वत्र स्थितः, विद्यमानः एवं रूपेणैव सः प्रधानः भवति। अतः अकरणत्वाच्च, करणत्वं नास्ति खलु, क्रिया नास्ति खलु, क्रिया तु एतस्मिन्नेव वर्तते। यस्यां क्रिया तत्करणं, क्रिया तु चक्षुरादिषु वर्तते, अतः उपकारकं भवति। एतद् उपकारकं कथम् इति यद् अकरणत्वात् एतस्य न भवति इत्यपि चिन्तयितुं न शक्यते। एतत् क्रियारहितमपि तत्र तत्र विद्यमानमेव कार्याय भवति। यद्यपि अत्र उच्छ्वासनिश्वासरूपक्रिया तु वर्तते एव, परन्तु उच्छ्वासनिश्वासरूपक्रिया यथा
दर्शनादिषु उपकारकं न भवति। चक्षुरादि इन्द्रियं विषयस्पर्शं करोति, तदानीं वस्तुनः दर्शनं भवति, साक्षात्कारो भवति। श्रोत्रेन्द्रियं शब्देन सह संयुक्तं भवति, अतः सः शब्दः वीचीतरङ्गन्यायेन अत्र प्राप्तः सन् एतस्य कृते शब्दसाक्षात्कारं जनयति। एवं रूपेण काचन क्रियाविशेषः तदपि आत्मा मनसा संयुज्यते, मनः इन्द्रियेण, इन्द्रियम् अर्थेन इत्यादि रूपेण या क्रिया व्यापारविशेषः वर्तते, तादृशरूपेण व्यापारविशेषः प्राणे नास्ति। मुख्यप्राणे तादृशः नास्ति। अतः क्रियारहितत्वात् अक्रियत्वात् जीवोपकरणभूतस्य प्राणस्य जीवोपकारकक्रियारहितत्वेपि जीवस्य कृते दर्शने उपकारकं भवति, स्पर्शने उपकारकं भवति, आघ्राणे उपकारकं भवति। एवं रूपेण उपकारकत्वं एतस्य प्राणस्य नास्ति। तथापि न दोषः उत्पादयितुं शक्यः। एतादृश उपकारकत्वं नास्ति खलु, अतः एषः वायुः मुख्यः प्राणः उपकारकः चक्षुरादिवत् न भवितुमर्हति इति न वक्तव्यं। दोषः न आस्थेयः। ततोऽप्यतिशायित उपकारकत्वम् एतस्मिन् प्राणे वर्तते। यतोहि उपकारकाणामपि उपकारकं तत् उपकारकरूपेण विद्यमानानाम् एतेषां चक्षुरादीनामपि उपकारं करोति, सहयोगं करोति। नाम सः मुख्यप्राणः वर्तते चेदेव एतत् इन्द्रियम् एतस्मिन् शरीरे भूत्वा क्रियावद्भूत्वा विषयस्पर्शं कृत्वा रूपसाक्षात्कारं कारयति, स्पर्शशब्दसाक्षात्कारं कारयति श्रोत्रेन्द्रियम्। क्रियावत्वम् एतेषु इन्द्रियेषु भवेत्, परन्तु तादृशक्रियावत्वम् एतस्मिन् मुख्यप्राणे नास्ति चेदपि ततोऽप्यतिशायित उपकारकत्वम् एतस्मिन् वर्तते। अतः उपकारप्रकारम् एतस्य दर्शयति श्रुतिः एव। तथा हि दर्शयति अक्रियत्वादस्य प्राणस्य जीवं प्रति उपकारविशेषणरूपक्रियारहितत्वात् यो दोषः उद्भाव्यते, सः दोषः एतस्मिन् प्राणे नास्ति। सः नास्ति। यतः उपकारविशेषः एतस्मिन् वर्तते मुख्यप्राणे। कोऽयं विशेषः? शरीरेन्द्रियधारणात्मकक्रिया एतस्यां वर्तते, एतस्मिन् प्राणे वर्तते। एतस्मिन् प्राणे क्रिया अस्ति। का क्रिया इति चेत् शरीर इन्द्रियधारणक्रिया वर्तते। श्रुतिरेव दर्शयति, उपकारप्रकारं दर्शयति श्रुतिः। यस्मिन् उत्क्रान्तः इदं शरीरं पापिष्ठतरमिव दृश्यते सवश्रेष्ठः इत्यादिना उपपाद्य वागादिमुख्यप्राणपर्यन्तानि करणानि प्रत्येकमभिधाय, वाक् मुख्यप्राणपर्यन्तमपि, वाक् श्रोत्रं चक्षुः जिह्वा पादः एवञ्च हस्तः सर्वमपि एकैकमपि बहिर्गच्छति। पादो गच्छति चेत् एषः पङ्गुरेव भवति, परन्तु स्थातुं न शक्नोति इति न, यन्त्रादिकम् उपादाय अन्यत्र अन्यत्र गच्छति। प्राणो नास्ति इति चेत् तेन एषः स्थातुं शक्नोति वा इति चेत् न शक्नोति। इदानीं तु किञ्चित् बलात् किमपि यन्त्रादिकं योजयित्वा कुर्वन्ति, तदपि बहुकालं न भवितुमर्हति। अतः वागादिमुख्यप्राणपर्यन्तानि करणानि प्रत्येकमभिधाय प्राणोत्क्रमणे
शरीरेन्द्रियशैथिल्यम् अभिधीयते। प्राणः यदा उत्क्रान्तो भवति तदानीं सम्पूर्णं शरीरमेव शिथिलं भवति। शरीरमेव इति चेत् केवलं शरीरं न, इन्द्रियादिकमपि शैथिल्यं प्राप्नोति, मनः अपि शिथिलतां प्राप्नोति, वागादिकर्मेन्द्रियाण्यपि सर्वाण्यपि शिथिलानि भवन्ति। अतः एतस्मिन् मुख्यप्राणे ततोऽप्यतिशायिता क्रिया वर्तते। अतः अक्रियत्वात् इदम् अकरणम् इति न चिन्तनीयं, सक्रियत्वात् इदं करणमेव भवति, उपकारकमेव भवति इत्यर्थः। उपकारकम् इति केवलं सामान्यम् उपकारकं न, उपकारकाणामपि उपकारकम् इत्येवं रूपेण भवति। अतः श्रेष्ठः अयं प्राणः। पंचवृत्तित्वं कथं? तर्हि पंचप्राणाः इति खलु वक्तव्यं। प्राणोपानो व्यानो उदानः इत्येवं रूपेण यत् पंचवृत्तिः अस्य मनोवत् व्यपदिश्यते। यथा मनः पंचवृत्तिः भवति, भिन्नभिन्नवृत्तिः भवति इत्यर्थः। मनः एव ह्रीः इति भवति, मनः एव भीः इति भवति, मनः एव अहम् इति भवति। मनसः एव विभिन्नवृत्त्या तस्य ह्रीः भीः धीः इत्यादिरूपेण उपपादनं भवति। तद्वत् प्राणस्यैव पञ्चधा वृत्तिः। मुख्यप्राणः एव सः यत्र यत्र भवति तत्र तन्नाम प्राप्नोति। मनः एव यत्र यत्र भवति तत्र ह्रीः भीः इत्यादि नाम प्राप्नोति। आत्मगत ज्ञानेन सह मनसः एकरीत्या सम्बन्धः भवति चेत् ह्रीः लज्जा इति भवति। अपररीत्या सम्बन्धः भवति चेत् कामः इति भवति, उद्वेगः इति भवति। कदाचित् मनसः सम्बन्धेन सा एव भीः इति भवति, भीतिः। अतः स्पष्टयति प्राणापानादि नाम विभागे एक एव प्राणः इत्याह। एक एव प्राणः। प्राणापानादि वृत्तिभेदात् प्राण एव पञ्चधा व्यपदिश्यते। कथं? मनोवत्। यथा मनः तथा। यथा एकमेव मनः कामादिवृत्तिभेदेन तैः शब्दैः अभिधीयते। मनः एव आत्मना सह संयुक्तः सन् विशिष्टबुद्ध्या कामः इति भवति, इच्छा इति भवति, भीः इति भवति, धीः इति भवति, ह्रीः इति भवति। मनसः एव संकल्पः कामः। श्रुतिः वदति तैस्तैः शब्दैरभिधीयते व्यपदिश्यते श्रुतिराह कामसंकल्पः। ह्रीर्भीर्येतत् सर्वं मन एव अपानादिप्राणपर्यन्तं व्यपदिश्य प्राणापानव्यान समान उदान इति खलु। एतत् सर्वं प्राण एव। प्राणापानादिकं सर्वमपि प्राण एव। एतत् सर्वं प्राण एव इति उपनिषदेव उपदिशति। विशेषेण व्यपदेशात् प्राण एव पञ्चवृत्तिः। तद्वृत्त्या प्राणः अपानः उदानः समानः व्यानः इत्येवं रूपेण व्यपदेश अर्हतां भजते। अतः विशिष्टवायुः एव प्राणः। वायुसामान्यं प्राणः न भवति। वायोः उच्छ्वासनिश्वासादिक्रिया प्राणः न भवति, न वायुक्रिये इति अत एव प्रोक्तम् आदिमं सूत्रम्। न वायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सह शिष्ट्यादिभ्यः। सह शिष्टिः, शिष्टिः नाम शासनम्, उपदेशः इत्यर्थः।
सः षष्ठी सहैव उपदेशः इति उपदेशादि उपदेशः एवञ्च इत्यादि योऽयं मुख्यप्राणः इत्यादिरूपेण तत्र तत्सजातीयत्वं वायुसजातीयत्वम् उपदिश्यते अकरणत्वाच्च न दोषस्तथा हि दर्शयति पञ्चवृत्तिर्मनोवद्व्यपदिश्यते इति सूत्रचतुष्टयात्मकम् इदं वायुक्रियाधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः। अग्रे श्रेष्ठगुणत्वाधिकरणम् इन्द्रियाधिकरणम् इत्यादि तत् अग्रिमे वर्गे आलोकयामः।